अस्य श्री शिवहृदय स्तोत्र महामंत्रस्य वामदेव ऋषिः पंक्यैच्छन्दः श्री सांब सदा शिव देवता ओम बीजं नमः शक्तिः शिवायेति कीलकं मम चतुर्वर्गफलाप्तये श्री सांब सदा शिव हृदय मंत्र जपे विनियोगः ऋष्यादिन्यासः वामदेव ऋषिभ्यो नमः शिरसि पंक्त्यै छन्दसे नमः मुखे श्री सांब सदा शिवाय देवतायै नमः हृदि ॐ बीजाय नमः गुह्ये नमः शक्तये नमः पादयोः शिवायेति कीलकाय नमः नाभौ विनियोगाय नमः इति करसंपुटे करन्यासः ॐ सदाशिवाय अंगुष्ठाभ्यां नमः नम गंगाधराय तर्जनीभ्यां नमः मम मृत्युंजयाय मध्यमाभ्यां नमः सिं शूलपाणये अनामिकाभ्यां नमः वाम पिनाकपाणये कनिष्ठिकाभ्यां नमः यम उमापतये करतलकरपृष्ठाभ्यां नमः अंगन्यासः ॐ सदाशिवाय हृदयाय नमः नम गंगाधराय शिरसे स्वाहा मम मृत्युंजयाय शिखाय वषट् सिं शूलपाणये कवचाय हुं वाम पिनाकपाणये नेत्रत्रयाय औषट् यम उमापतये अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् वामां कन्यस्तवामेतर करकमलयास्तधा वामहस्ता न्यस्ता रक्तोत्पलायः स्तनपरिबिलसद्वा महस्तप्रियायाः सर्वाकल्पाभिरामो धृतपरशुः मृगाभीष्टदः काञ्चनाभः ध्येयः पद्मासनस्थः स्मरललितवपुः संपदे पार्वतीशः ॐ प्रणवो मे शिरः पातु माया बीजं शिखां मम प्रासादो हृदयं पातु नामो नाभिं सदावतु लिंगं मे शिवः पायादष्टार्णं सर्वसंधिषु ध्रुवः पादयुगं पातु कटिं माया सदावतु नमः शिवाय कंठं मे शिरो माया सदावतु शक्त्याष्टान्नः सदा पायादापादतलमस्तकम् सर्वदिक्षु च वर्णव्याहृत् पञ्चार्णः पापनाशनः वाग्बीजपूर्वः पञ्चार्णो वाचां सिद्धिं प्रयच्छतु लक्ष्मीं दिशतु लक्ष्यार्दः कामाद्यकाममिच्छतु परापूर्वस्तु पञ्चार्णः परलोकं प्रयच्छतु मोक्षं दिशतु ताराद्यः केवलं सर्वदावतु
त्र्यक्षरी सहितः शम्भुः त्रिदिवं संप्रयच्छतु सौभाग्य विद्या सहितः सौभाग्यं मे प्रयच्छतु षोडशी संपुटतः शम्भुः सर्वदा मां प्ररक्षतु एवं जातस भेदानी विद्यायाः सर्वदावतु सर्वमंत्रस्वरूपश्च शिवः पायन् निरन्तरं यंत्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणी वामे गणपतिः पातु श्री दुर्गा पुरतो वतु क्षेत्रपालः पश्चिमे तु सदा पातु सरस्वती आधारशक्तिः कालाग्निरुद्रो मांडूकसंज्ञितः आदिकूर्मो वराहश्च अनन्तः पृथिवी तथा एतान् मां पातु पीठाधः स्थिताः सर्वत्र देवताः महानवे जलमये मां पायातु अमृतार्णवः रत्नद्वीपे च मां पातु सप्तद्वीपेश्वरत्तदा तथा हिमगिरिः पातु गिरिकाननभूमिषु मां पातु नन्दनोद्यानं वापिकोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसहेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलं गृहं मे पातु देवस्य रत्ननिर्मितमण्डपम् आसने शयने चैव रत्नसिंहासनं तथा धर्मं ज्ञानं च वैराग्यमैश्वर्यं चानुगच्छतु अथा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा अथा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा मूलं विद्या तथा कन्दो नालं पद्मं च रक्षतु पत्राणि मां सदा पातु केसराः कर्णिकावतु मण्डलेषु च मां पातु सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातु अन्तरात्मान्तरात्मकं पातु मां परमात्मापि ज्ञानात्मा परिरक्षतु वामा ज्येष्ठा तथा श्रेष्ठा रौद्री काली तथैव च कलपूर्वा विकरणी बलपूर्वा तथैव च बलप्रमथनी चापि अस्य श्रीशिवहृदयस्तोत्रमहामन्त्रस्य वामदेव ऋषिः पङ्क्तिच्छन्दः श्रीसाम्ब सदाशिवदेवता ॐ बीजं नमः शक्तिः शिवायेति कीलकं मम चतुर्वर्गफलाप्तये श्रीसाम्ब सदाशिवहृदयमन्त्रजपे विनियोगः ऋष्यादिन्यासः वामदेवऋषिभ्यो नमः शिरसि पङ्क्तिच्छन्दसे नमः मुखे श्रीसाम्ब सदाशिवाय देवतायै नमः हृदि ॐ बीजाय नमः गुह्ये नमः शक्तये नमः पादयोः शिवायेति कीलकाय नमः नाभौ विनियोगाय नमः इदि करसंपुटे
शङ्करन्यासः ॐ सदाशिवाय अङ्गुष्ठाभ्यां नमः नं गङ्गाधराय तर्जनीभ्यां नमः मं मृत्युञ्जयाय मध्यमाभ्यां नमः सिं शूलपाणये अनामिकाभ्यां नमः वां पिनाकपाणये कनिष्ठिकाभ्यां नमः यं उमापतये करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः ॐ सदाशिवाय हृदयाय नमः नं गङ्गाधराय शिरसे स्वाहा मं मृत्युञ्जयाय शिखाय वषट् सिं शूलपाणये कवचाय हुं वां पिनाकपाणये नेत्रत्रयाय औषट् यं उमापतये अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् वामां कन्यस्तवामेतर करकमलयास्तधा वामहस्ता न्यस्ता रक्तोत्पलायः स्तनपरिबिलसद्वा महस्तप्रियायाः सर्वाकल्पाभिरामो धृतपरशुः मृगाभीष्टदः काञ्चनाभः ध्येयः पद्मासनस्तः स्मरललितवपुः सम्पदे पार्वतीशः ॐ प्रणवो मे शिरः पातु मायाबीजं शिखां मम प्रासादो हृदयं पातु नामो नाभिं सदावतु लिङ्गं मे शिवः पायादष्टार्णं सर्वसन्धिषु ध्रुवः पादयुगं पातु कटिं माया सदावतु नमः शिवाय कण्ठं मे शिरो माया सदावतु शक्त्याष्टान्नः सदा पायादापादतलमस्तकम् सर्वदिक्षु च वर्णव्याहृत्पञ्चार्णः पापनाशनः वाग्बीजपूर्वः पञ्चार्णो वाचां सिद्धिं प्रयच्छतु लक्ष्मीं दिशतु लक्ष्यार्दः कामाद्यकाममिच्छतु परापूर्वस्तु पञ्चार्णः परलोकं प्रयच्छतु मोक्षं दिशतु ताराद्यः केवलं सर्वदावतु त्र्यक्षरी सहितः शम्भुः त्रिदिवं सम्प्रयच्छतु सौभाग्यविद्यासहितः सौभाग्यं मे प्रयच्छतु षोडशी सम्पुटतः शम्भुः सर्वदा मां प्ररक्षतु एवं जातसभेदानि विद्यायाः सर्वदावतु सर्वमन्त्रस्वरूपश्च शिवः पायन्निरन्तरं यन्त्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणी वामे गणपतिः पातु श्री दुर्गा पुरतोवतु क्षेत्रपालः पश्चिमे तु सदा पातु सरस्वती आधारशक्तिः कालाग्निरुद्रो माण्डूकसंज्ञितः आदिकूर्मो वराहश्च अनन्तः पृथिवी तथा एतान् मां पातु पीठाधः
स्थिताः सर्वत्र देवताः महानवे जलमये मां पायात् अमृतानवः रत्नद्वीपे च मां पातु सप्तद्वीपेश्वरः तदा तदा हिमगिरिः पातु गिरिकाननभूमिषु मां पातु नन्दनोद्यानं वापिकोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसहेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलं गृहं मे पातु देवस्य रत्ननिर्मितमण्डपम् आसने शयने चैव रत्नसिंहासनं तथा धर्मं ज्ञानं च वैराग्यमैश्वर्यं चानुगच्छतु अथा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा अथा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा मूलं विद्या तथा कन्दो नालं पद्मं च रक्षतु पत्राणि मां सदा पातु केसराः कर्णिकावतु मण्डलेषु च मां पातु सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातु अन्तरात्मान्तरात्मकं पातु मां परमात्मापि ज्ञानात्मा परिरक्षतु वामा ज्येष्ठा तथा श्रेष्ठा रौद्री काली तथैव च कलपूर्वा विकरणी बलपूर्वा तथैव च बलप्रमथनी चापि सर्वभूतदमन्यथा मनोन्मनी